वक्रतुंड हाँ ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा वागर्थाविव संपृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। अग्रे अद्य रघुवंशस्य प्रथमश्लोकं पश्यामः इति चिन्तितम्। काव्यं द्विविधं दृश्यं श्रव्यम् इति वयं ज्ञातवन्तः। दृश्यकाव्ये रूपकम् उपरूपकम् इत्यपि दृष्टवन्तः। तदनन्तरं श्रव्यकाव्ये तु गद्यं पद्यं चम्पूः। तत्र महाकाव्यं खण्डकाव्यं मुक्तकम् इत्यपि वयं पठितवन्तः। अग्रे श्लोकस्य अध्ययनं कथं करणीयम् इत्युक्ते तत्र पदच्छेदः एकं श्लोकं स्वीकृत्य तस्य प्रथमं पदच्छेदं करणीयं। तदनन्तरं तत्र सन्धिः किमस्ति इति द्रष्टव्यं। तदनन्तरं श्लोकस्य सामान्यार्थः किं भवति इत्यपि द्रष्टव्यम्। तदनन्तरं वाक्यविश्लेषणं करणीयम्। तत्र वाक्यस्य किं किं इत्युक्ते विभक्तिः एतत् सर्वम्। अग्रे अन्वयरचना तु भवन्तः पठितवन्तः एव इतः पूर्वं। तथा एव अत्रापि श्लोकस्य अन्वयरचना करणीया। तदनन्तरं प्रतिपदार्थः प्रत्येकस्य पदस्य सम्यक् विश्लेषणं करणीयम्। अनन्तरं व्याकरणांशाः तत्र समासः तदनन्तरं कृदन्तः अस्ति चेत् तस्य धातुः कः एतत् सर्वं द्रष्टव्यम्। अलङ्कारः इदानीं वयम् अलङ्कारं किञ्चित् पठितवन्तः। अतः अत्र किम् अलङ्कारस्य विषये अलङ्कारस्य प्रयोगं कविना कृतम् इति द्रष्टव्यम्। तदनन्तरं छन्दः छन्दसां विषये इदानीमेव वयं पश्यामः। तदनन्तरं व्याख्यानतः विशेषांशाः किञ्चित् विशेषविषयान् वयं तत्र ज्ञातुं शक्नुमः चेत् तस्यापि पठनीयं भवति। इदानीं रघुवंशस्य प्रथमसर्गस्य प्रथमश्लोकं स्वीकुर्मः। हेमा भगिनी पठति वा एकवारम्? रघुवंशं प्रथमः सर्गः प्रथमश्लोकः। वागर्ताविव सम्पृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र
वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र प्रथम सोपानं किमस्ति? पदच्छेदः करणीयः। माधुरी महोदये, पदच्छेदं कर्तुं शक्यते वा? अहं प्रयत्नं करोमि। वागर्थ इव संपृक्तौ वाक् अर्थ प्रतिपत्तये जगतः पितरौ वन्दौ पार्वती परमेश्वरौ। वागर्थाविव अहं न सम्यक् जानामि महोदये। भाग्य महोदये, Mahoday, is that me? Bhagya Mahoday, हाँ, I couldn't hear you properly. Who did you भाग्य call? एव। तत्र Okay. पदच्छेदः वागर्थौ इव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती वागर्थौ इव वाकर्थौ। अत्र वाक् अर्थौ इव संपृक्तौ वाक् अर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परम ईश्वरौ। Mahoday, Iva is a separate word, right? So Vak Artho can be hyphenated, but Iva is a separate word, right? Should be a comma between Artho and Iva. पदच्छेदः कथं भवति इति तत्र केवलं द्रष्टव्यम् इति तत्र हाइफन् कृतमस्ति। वाक् अर्थौ इव संपृक्तौ वाक् अर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परम ईश्वरौ। अग्रिमसोपानं किमस्ति? सन्धिः। तत्र शारदा महोदये, भवती वदति वा? शारदा महोदये, श्रूयते वा? अस्तु, शरद जोशी महोदय। दिलीप महोदय, वदतु महोदय। अत्र द्वे सन्धि दृश्यते, पितरौ तथा पार्वती परमेश्वरौ। वदतु, कीदृशः सन्धिः दृश्यते अत्र? पितरौ इत्युक्ते पार्वती परमेश्वर, पार्वती परमेश्वर, पार्वतेः परमेश्वर। दिलीप पंडकर इत्यस्य। आं महोदय। वाग् अर्थौ इव यणसन्धि यणसन्धि नास्ति, अयवायावसन्धि नास्ति वा? एकनिमिषं, वदतु महोदय। वागर्थ प्रतिपत्तये तदनन्तरं पार्वती परमेश्वरौ, पार्वती च परमेश्वरः च।
अत्र सन्धिः एव वक्तव्यं समासम् अनन्तरं। समानान्तरम्। वागर्थौ इव। अहं वदामि वा? माधुरी महोदय वदतु। वाक् अर्थौ वागर्थौ जस्त्व संधि। अर्थौ इव अर्थाविव यान्तावान्त संधि। परम ईश्वरौ परमेश्वरौ गुणसंधि गुणसंधिः। जगतः पितरौ उपध्मानीय। सम्यक्। अत्र वाक् अर्थौ वागर्थौ इति जष्ट्वसन्धिः। जष्ट्वसन्धेः नियमः कः? वदतु महोदय। आम् वदामि। प्रथम वर्गस्य प्रथम वर्णः तत् स्थाने तृतीय वर्ण आगच्छति। कदा? त वर्ग अहं सम्यक् न वक्तुं शक्नोमि। भाग्या महोदय भवती वदति वा? जष्ट्वसन्धि। First, we call it first row is replaced by the third row, like she's saying, right? Kada? First row is replaced by first letter is replaced by third letter. But when it is followed by swara, तथा मृदु व्यंजन। शरद जोशी महोदय किं? द्वितीय पदे न श्रूयते। मृदु व्यंजनम् अस्ति तत्। स्वरम या मृदु व्यंजन। अस्तु। अग्रे वागर्थाविव इत्यत्र यान्तवान्तादेशसन्धिः। तदनन्तरं वाक् अर्थ इत्यत्रापि जष्ट्वसन्धिः भवति। परम ईश्वरौ तत्र गुणसन्धिः। जगतः पितरौ इत्यत्र उपध्मानीयः तत्र विसर्गस्य अनन्तरं पकारः अथवा फकारः अस्ति चेत् तत्र वयं अर्धविसर्गमेव अर्धविसर्गस्य एव उच्चारणं कुर्मः। पकारस्य फकारस्य पूर्वं विसर्गः अस्ति चेत् अर्ध तत्र जगतः पितरौ इत्यस्ति किल, किन्तु तत्समये जगतः पितरौ इति वक्तव्यम्। तदनन्तरं तत्र एवं तत्र तस्य चिह्नम् एवं भवति। कः फलति, कः फलति। एवमेव अन्यदपि अस्ति अत्र जिह्वामूलीयः इति। तस्य अत्र प्रसक्तिः नास्ति, किन्तु सामान्यतया उपध्मानीयस्य विषयस्य चर्चा भवति चेत् जिह्वामूलीयः इत्युक्ते किमपि वयं जानीमः। अत्र किं भवति, ककारस्य अथवा खकारस्य अनन्तरं तस्य पूर्वं विसर्गः अस्ति चेत् तदा अर्धविसर्गसदृशः सदृशं चिह्नं लिख्यते। तत्रापि कः करोति इत्यत्र कः करोति।
अवगतं वा? अतः अत्र जगतः पितरौ इति तत्र उपध्मानीयः इति वदामः। अवगतम्? अग्रे महोदय महोदय हा, वागर्थाविव हा, अत्र वागर्थाविव अत्र वागर्थौ इव हा। इति लेखनीयं वा? इत्युक्ते पदच्छेदस्य यान्तावन्तः समये सन्धि एवं पदच्छेदः भवति किल, तत् समये तथा लेखनीयं। यदा श्लोकस्य एव लेखनीयं चेत् तथा एतदेव सम्यक् भवति, वागर्थाविव एव। आम् तस्य आम्। विवरणं कुर्मः किल, तत् समये एव तस्य छेदः भवति, अन्यथा न। किमर्थम् इत्युक्ते तत्र तत् छन्दोभङ्गः भवति, अतः एवमेव लेखनीयम् अथवा पठनीयम्। अवगतं वा? अग्रे श्लोकस्य सामान्यार्थः किम्? डाक्टर् मञ्जरी महोदय वदति वा? मञ्जरी महोदय। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे जगतः पितरौ जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वागर्थाविव क्रियापदम् अस्ति। तत्र सामान्यार्थः कः? श्लोकं पठित्वा किं ज्ञायते? श्लोकः किं वदति? अन्यः कोऽपि वक्तुम् इच्छति वा? अहं वदामि वा? हेमा महोदये वदतु। अत्र अहं पार्वती परमेश्वरौ नमामि इति उक्तः। कीदृशौ ते कीदृशौ तौ जगतः पितरौ इति माता च पिता च इति पितरौ। कीदृशौ वाग् च अर्थौ इव सम्पृक्तौ युक्तौ। They are like the word and the meaning. They are together. किमर्थं वन्दे वागर्थ प्रतिपत्तये. That is our what I want to achieve by praying to them. Vagartha for understanding, to gain the knowledge of the word and the meaning. इत्युक्ते यौ शब्द अर्थौ इव सर्वदा परस्पर समवेतौ। समवेतः इत्युक्ते तत्र पृथक्करणं न शक्यते। It cannot be separated, word and the meaning. तादृश शब्द अर्थौ इव यौ सर्वदा परस्पर समवेतौ। तत्र अर्धनारी तत्त्वम् इति शक्यते वा इति वक्तुं शक्यते वा? वक्तुं शक्यते। तादृशौ प्रपञ्चस्य माता पितरौ पार्वती परमेश्वरौ
नमामि। किमर्थं नमामि? शब्दार्थयोः सिद्ध्यर्थम्। अवगतं वा? यौ शब्द अर्थौ इव सर्वदा परस्पर समवेतौ तादृशौ प्रपञ्चस्य मातापितरौ पार्वती परमेश्वरौ नमामि। किमर्थमित्युक्ते शब्दार्थयोः सिद्ध्यर्थम् अथवा शब्दार्थयोः सिद्ध्यर्थं नमामि इत्यपि वक्तुं शक्यते। एकनिमिषं बहु ध्वनिः आगच्छति। अहम् श्रूयते वा? हा भगिनी श्रूयते। तत्र मम प्रतिवेशिन्याः गृहे शुनकः तत्तु क्रीडति, तस्य अत्यधिकध्वनिः भवति, अतः अस्तु क्षम्यताम्। इदानीम् अत्र सामान्यार्थं तु वयं दृष्टवन्तः। इदानीम् अग्रिमसोपानमस्ति वाक्यविश्लेषणम्। वाक्यविश्लेषणम् इत्युक्ते तत्र प्रथमं किं कुर्मः, तत्र क्रियापदं किम् इति पश्यामः। शुभदा महोदये वदति वा? क्रियापदं वन्दे अस्ति। वन्दे इति क्रियापदम्। अनन्तरं कौ वन्दे पार्वती परमेश्वरौ कीदृशी पार्वती परमेश्वरौ जगतः पितरौ पार्वती परमेश्वरौ। तत्र प्रथमं वयं किं कुर्मः इत्युक्ते विभक्तिपदानां विषयं पश्यामः। अत्र विभक्तिः का विभक्तिः अस्ति सर्वत्र? सम्पृक्तौ इति द्वितीया विभक्तिः अस्ति। अग्रे पितरौ द्वितीया द्विवचनं, पार्वती परमेश्वरौ द्वितीया द्विवचनं। पार्वती परमेश्वरौ। अत्र क्रियापदं वन्दे इत्यस्ति। द्वितीया पदानि इत्युक्ते सम्पृक्तौ, पितरौ, पार्वती परमेश्वरौ इति। अन्यत् किमपि विभक्तिः अस्ति वा अत्र? कस्य पितरौ जगतः पितरौ? न, तत्र विभक्तिः अन्य विभक्तिः द्रष्टुं शक्यते वा?
अत्र वागर्थप्रतिपत्तये जगतः जगतः पञ्चमी वा षष्ठी? वागर्थप्रतिपत्तये चतुर्थी अस्ति वा? सम्यक् वागर्थप्रतिपत्तये जगतः षष्ठी एकवचनं। जगतः षष्ठी षष्ठी विभक्तिः अस्ति जगतः। एवं वाक्यविश्लेषणम् इत्युक्ते तत्र विभक्तिः क्रियापदं किमस्ति इति प्रथमं द्रष्टव्यं। तदनन्तरं विभक्तिः विभक्तयः सन्ति चेत् तत् किमिति द्रष्टव्यम्। अग्रे अव्ययम् अस्ति वा अत्र? इव इव तत्र किं भवति? वागर्थाविव इत्येव स्वीकरणीयम्। इत्युक्ते तत्र वागर्थशब्दः इव इति शब्देन सह अव्ययमेव भवति। अवगतं वा? सम्पूर्णपदं वागर्ताविव इति अव्ययम्। किन्तु वन्दे अत्र द्वे पद पदद्वयमस्ति। तत्र विशेषम् एकं विषयमस्ति। तद् अग्रे तस्य चर्चां कुर्मः। इदानीं तु तत्र अव्ययम् इत्युक्ते वागर्थाविव इत्येव स्वीकरणीयम्। महोदय वागर्थौ द्वितीयविभक्तौ अस्ति वा? वागर्थौ तत्र पृथक्तया न लिखितं किल? न लिखितं, किन्तु द्वे पदम् अस्ति। द्वितीयविभक्तौ द्विवचनम् अस्ति तत् पदम्। अत्र तादृशं चिन्तनमस्ति चेत् तत्र सर्वं प्रत्येकं पदं वयं पृथक् कुर्मः। अत्र एवं नास्ति। अत्र वाक्यविश्लेषणम् इत्युक्ते तत्र किं किं पदं दत्तमस्ति तस्य तादृश एव स्वीकरणीयः। अतः पार्वती परमेश्वरौ वागर्थप्रतिपत्तये किल? एवमेव अव्ययम् इत्यत्र वागर्थाविव। अत्र वागर्थाविव इति एकं पदमस्ति, तद् अव्ययम्। सम्पृक्तौ वागर्थप्रतिपत्तये इति एकं पदं, जगतः इति एकं पदम् एवम्। अवगतं वा? अवगतम्। अग्रे पश्यामः वा? इदानीम् आकाङ्क्षाक्रमेण अन्वयः करणीयः। तत्र कोऽपि वक्तुम् इच्छति वा कथं भवति इति? वन्दे क्रियापदमस्ति वन्दे। वन्दे इति वन्दे कस्मै वन्दे इति क्रियापदम्। अग्रे कौ वन्दे तत्र वन्दे अहं वन्दे इति अहं वन्दे इति कौ वन्दे अहं वन्दे पितरौ वन्दे। पार्वती परमेश्वरौ वन्दे। तत्र पार्वती परमेश्वरौ इत्युक्ते उमा महेश्वरौ। तत्र अर्थः अपि पठितव्यः। अग्रे कीदृशौ पार्वती परमेश्वरौ? जगतः पितरौ। सम्पृक्तौ। सम्पृक्तौ इत्युक्ते नित्यसम्बद्धौ। नित्य इस् एटर्नल, always. अतः सम्पृक्तौ इत्युक्ते नित्यसम्बद्धौ। तयोः पृथक्करणं न शक्यते।
तदनन्तरं कथं सम्पृक्तौ वागर्ताविव सम्पृक्तौ सम्यक् वागर्थाविव इत्युक्ते शब्दार्थाविव शब्दः अर्थः इव they are together नित्यसम्बद्धः तादृशौ अग्रे तत्र प्रथमं वयं किं कृतवन्तः वन्दे इति स्वीकृतवन्तः क्रियापदं तदनन्तरं कौ वन्दे इति दृष्टवन्तः तदनन्तरं कीदृशौ पार्वती परमेश्वरौ इत्यपि दृष्टवन्तः अनन्तरं कथं सम्पृक्तौ इत्यपि पठितवन्तः इदानीं पुनः कीदृशौ पितरौ वागर्था प्रतिपत्तये नो नो पितरौ वागर्ताविव अत्र इत्युक्ते वागर्थाविव सम्पृक्तौ पुनः कीदृशौ जगतः पितरौ पितरौ जगतः पितरौ पितरौ एवं प्रत्येकस्य शब्दस्य एवं आकाङ्क्षाक्रमेण अन्वयः करणीयः कस्य पितरौ इत्युक्ते जगतः पितरौ तदेव सम्यक् कस्य पितरौ किमर्थं? जगतः किमर्थं? जगतः इत्युक्ते लोकस्य तदनन्तरं किमर्थं वन्दे किमर्थं वन्दे वागर्थप्रतिपत्तये वागर्थप्रतिपत्तये तत्र शब्दार्थयोः तत्र टङ्कणदोषः अस्ति शब्दार्थयोः सिद्ध्यर्थम् अहं वन्दे अवगतं वा प्रत्येकस्य श्लोकस्य एवं अध्ययनं कुर्मः चेत् एकस्य काव्ये सप्तशत नूतन शब्दानां अवगमनं भविष्यति पुरातन काले एव गुरुकुले इदानीमपि एवमेव पाठ्यक्रमः वर्तते तदा किं भवति प्रत्येकस्य श्लोकस्य पुनः पुनः वयं तस्य उच्चारणं कुर्मः अतः श्लोकः अपि अस्माकं स्मृतिपटले भविष्यति एवं पुनः पुनः अभ्यासः अग्रे अग्रे पश्यामः वा अग्रे अन्वयः तत्र वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वागर्थ प्रतिपत्तये वन्दे अत्र वागर्थाविव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वागर्थ प्रतिपत्तये वन्दे तत्र भावार्थः इत्यस्ति भावार्थः इति कोऽपि वक्तुम् इच्छति वा अस्तु तत्र शब्दार्थाविव नित्यसम्बद्धौ लोकस्य मातापितरौ उमामहेश्वरौ शब्दार्थयोः सिद्ध्यर्थं नमामि अवगतं वा नित्यसम्बन्धौ इत्युक्ते किम् Nitya is eternal, always. It cannot be separated or it cannot be destroyed. Nitya ityukte, it is eternal. It always exists. महोदये प्रतिपत्तये इत्युक्ते
प्रतिपादनं सिद्ध्यर्थं सिद्ध्यर्थं प्रतिपत्तिः चतुर्थी। पत्तिः। अग्रे पश्यामः वा? एकवारं महोदय हा शुद्धार्थे ऐ एम् जस्ट् रैटिङ्ग् इट् रैटिङ्ग् अनन्तरं प्रथमं ओके इदानीम् अग्रिमसोपानमस्ति व्याकरणांशाः। अत्र किं कुर्मः? वागर्थाविव इति शब्दं स्वीकुर्मः। तस्य अव्ययम् इति दृष्टवन्तः। एवमेव सम्पृक्तौ इत्यस्ति किल, तत्र एकनिमिषं। तत्र वाक् च अर्थः च वागर्थौ इति द्वन्द्वसमासः। तस्य अग्रे पठिष्यामः द्वन्द्वसमासस्य विषये, अतः चिन्ता मास्तु। अन्यः किमपि समासः अस्ति वा अत्र? पार्वती पार्वती परमेश्वर। अत्र पितरौ अपि समासः। अस्तु अस्तु। माता च पिता च पितरौ। अत्र वागर्थाविव तस्य शब्दस्य विषये तत्र केवलसमासः इति अस्ति। तदपि अग्रे पठिष्यामः, किन्तु इदानीं ज्ञातव्यं तत्र वागर्थाविव इति शब्दः आगच्छति चेत् तत्र द्वन्द्वसमासः अस्ति, अनन्तरं केवलसमासः अपि भवति इति। वाक् च अर्थः च वागर्थौ, वागर्थौ इव केवलसमासः। वागर्थाविव इत्यत्र एकम् अमरकोशस्य पङ्क्तिं स्वीकुर्मः चेत् अर्थः कः? ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती इति अमरकोशः वदति। तत्र वाक् इत्युक्ते गीः, वाणी, भाषा ब्राह्मी इति बहु शब्दाः सन्ति, तस्य सिनोनिम्स्, पर्यायपदाः इति। समानार्थी। तदनन्तरम् अर्थः इत्यस्ति किल, वागर्थ। तत्र अर्थः इत्युक्ते तत्र अभिधेयः रै इत्युक्ते धनं, वस्तु, प्रयोजन, निवृत्तिः इत्युक्ते किं वदामः, टु रिमूव् सम्थिङ्ग् इति। अतः तत्र मशकार्थः धूमः। तत्र मशकः इत्युक्ते मस्किटो। तस्य निवारणार्थं किं कुर्मः? धूमस्य उपयोगं कुर्मः। तादृश अर्थे अपि भवति। तदनन्तरम् अभिधेयः इत्युक्ते मीनिङ्ग् इति वदामः किल, तादृश अर्थे। तदनन्तरं रै इत्युक्ते धनं, वस्तु इत्युक्ते पदार्थः। किमपि पदार्थः अस्ति चेत् तस्यापि विषये अर्थः इति, तस्य इत्युक्ते कस्मिन्नपि वस्तुनः विषये एतत् प्रयोगं कर्तुं शक्यते। प्रयोजनम् इदानीं तत्र पठितवन्तः, बालार्थं क्षीरम् इति। प्रयोजनं तत्र प्रयोजन तस्य कृते इति। अतः अर्थशब्दस्य विभिन्न अर्थाः भवन्ति।
अत्र सिनोनिम्स् इति नास्ति। अवगतं वा? अत्र गी वाक् वाणी तत्र सिनोनिम्स् एव। सरस्वती अत्र तु विभिन्नार्थकाः। अर्थशब्दस्य अर्थ धूम एव भवति वा? धूम न धूमः इत्युक्ते निवृत्ति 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 अर्थ निवृत्ति किमर्थं वाट् फार् निवृत्तिषु मशकार्थः धूमः बालार्थं दुग्धं धूमः इत्युक्ते उदाहरणं तदेव। अर्थस्य पर्पस् अवगतं वा? सम्यक् न जानामि। महोदय, इदानीं यु वाण्ट् टु रिमूव् सम्थिङ्ग्, किमपि दायकः अस्ति अथवा अप्रयोजकः अस्ति, तादृशसमये तस्य निवारणं कर्तुम् इच्छामः। तदा निवृत्ति इति अर्थे किञ्चित् प्रयोगः भवति, तस्यापि अर्थः इति वदामः। अत्र मशकार्थः धूमः। मशकं वयम् इच्छामः वा? न इच्छामः। अतः किं कुर्मः? तत्र धूमस्य प्रयोगं कृत्वा मशकस्य निवारणं कुर्मः। धूमः अस्ति चेत् मशकः तत् निर्गच्छति इति। रोगार्थम् औषधं रोगार्थम् आरोग्यार्थम् औषधम् आरोग्यार्थं किल रोगार्थम् औषधं निवृत्ति for the relief from disease you want you use the medicine rogartham औषधं तथा आरोग्यार्थम् औषधम् इत्यस्य प्रयोजनं तत्र प्रयोजन हेतु भवति। रोगार्थम् औषधम् इति तत्र निवृत्ति हेतु। सम्यक्। अतः औषधः औषधं किमर्थं स्वीकुर्मः? रोगस्य निवारणार्थम्। तदनन्तरम् आरोग्यस्य लाभः भवति, तत्र प्रयोजनम् एवं प्रयोजनार्थः निवृत्त्यर्थः एवम्। अवगतं वा महोदये? अन्यदेकमपि उदाहरणं दातुम् इच्छन्ति वा अत्र? पिपासार्थं जलं पिपासार्थं जलं तत्र प्रयोजनं वा निवृत्तिः? निवृत्ति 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 पिपासायाः निवृत्तिः। अवगतं वा? आमाम् आम् स्पष्टम्। अग्रे पश्यामः वा? सम्पृक्तौ इत्यत्र तत्र किं भवति? तत्र सम्पृक्तौ इत्यत्र अकारान्तः पुल्लिङ्गः द्वितीया विभक्तिः इति वयं जानीमः। तदनन्तरं कृदन्तः तत्र सम् इति उपसर्गः, पृच् इति धातुः, तदनन्तरं त इति प्रत्ययः। पृच् धातुः किं वदति? तत्र कनेक्टेड इत्युक्ते कनेक्टेडनेस इति वदामः किल, तादृश अर्थः भवति पृच् धातोः। पृच्छति पृच्छतः पृच्छन्ति। That is to ask that. तत्तु प्रश्नार्थकः। अत्र पृच् इत्युक्ते कनेक्टेड एवं। तत्र प्रच् इति भवति न, तत्र पृच्। अतः सम्पृक्
पृक्तौ तत्र चकारस्य लोपः भवति पृक्तौ इति भवति सम्पृक्तौ अवगतं वा अग्रे तत्र वागर्थप्रतिपत्तये इत्यस्ति इदानीं किं किं कृतवन्तः वागर्थाविव तस्य सम्यक् अभ्यासं कृतवन्तः तदनन्तरं सम्पृक्तौ इति विषयं ज्ञातवन्तः इदानीं वागर्थप्रतिपत्तये पदं स्वीकुर्मः तत्र इकारान्तः स्त्रीलिङ्गः कथं प्रतिपत्ति प्रतिपत्तिः इकारान्तः स्त्रीलिङ्गः विपत्ति तत्र चतुर्थी विभक्तिः पूर्वमेव उक्तं सर्वे उक्तवन्तः चतुर्थी विभक्तिः प्रतिपत्तये इति अस्तु अग्रे एकवचनं तदनन्तरं वाक् च अर्थः च वागर्थौ इति द्वन्द्वसमासः वागर्थयोः प्रतिपत्तिः तस्यै इति षष्ठी तत्पुरुषसमासः भवति अग्रे तत्र प्रति पद तिन् इति तिन् प्रत्ययः आगच्छति एतत् तिन् प्रत्ययः स्त्रीलिङ्गस्य विषये तस्य प्रयोगः भवति तत्र भावार्थे तिन् इति सूत्रमस्ति पाणिनीयसूत्रम् अग्रे पश्यामः वा प्रातिपदिकं किम् अस्ति कुत्र वागर्थप्रतिपत्तये प्रातिपदिकं किम् अस्ति प्रतिपत्ति एव अग्रे पश्यामः वा अत्र व्याकरणांशाः इत्यत्र जगतः इति स्वीकुर्मः चेत् तत्र तकारान्तः नपुंसकलिङ्गः षष्ठी विभक्तिः एकवचनं प्रातिपदिकं किं जगत् जगत् तत्र अमरकोशः किं वदति जगति लोको विष्टपं भुवनं जगत् इति इत्युक्ते जगति इति स्त्रीलिङ्गशब्दः अपि अस्ति तदनन्तरं लोकः इति पुंलिङ्गशब्दः विष्टपं भुवनं जगत् एतत् सर्वं नपुंसकलिङ्गशब्दाः पितरौ इत्यत्र ऋकारान्तपुल्लिङ्गः द्वितीया विभक्तिः द्विवचनम् अस्तु तत्र माता च पिता च पितरौ इति एकशेषः एकशेषद्वन्द्व एकशेषः इत्युक्ते किम् एकमेव शेषं तत्र माता पिता द्वे माता च पिता च समाहारद्वन्द्वः एकेन शब्देन द्वयोः अर्थबोधः भवति तत्र एकशेषः इति समासः वा द्वयमपि मन्ये एकशेषः इति वदामः चेत् तत्र समासः इति स्वीकुर्मः वा एकशेषवृत्ति तदेव वृत्तिः तत्र समासः इति न कथ्यते तत्र किं भवति पूर्वं पदद्वयं भवति तदनन्तरं तस्य एकमेव पदं तस्य एकमेव पदस्य पदं वयं शृण्मः अतः तत्र एकशेषवृत्तिः इति चिन्तनीयं तत्र माता च पिता च
पितरौ पितरौ इत्यागतः किल, अतः एकशेषः। द्वौ शब्दस्य एकशब्दशेषः हाँ, शब्दद्वयमस्ति पूर्वं, तस्य एकमेव represented by only one word एवं। अस्तु, अमरकोशः सम्यक् न श्रूयते। हाँ, किं महोदय? हाँ, अस्तु, माता पितरौ पितरौ मातरपितरौ प्रसूजनयितारौ इति अमरकोशः वदति। तत्र माता पितरौ इति वदामः चेत् तदा किं भवति? पितरौ तदेव, पितरौ इत्यत्र एकशेषः, मातरपितरौ इत्यपि तत्र अन्यत् एकं कार्यं भवति तत्र, अतः मातरपितरौ इति वदामः। तदनन्तरं प्रसूजनयितारौ, अस्माकं जननस्य कारणं तौ, अतः प्रसूजनयितारौ इति अमरकोशः वदति। अवगतं वा? अग्रे वन्दे इत्यस्ति, तत्र आत्मनेपदी उत्तमपुरुष एकवचनं। वन्द् इति धातुः, आत्मनेपदी, लट् लकारः लट् लकारः उत्तमपुरुषः। तत्र सम्पूर्णं वन्द् धातोः लट् लकारस्य प्रथमपुरुषस्य किं भवति? वन्दते वन्देते वन्दन्ते वन्दसे वन्देते वन्दध्ये वन्दे वन्दावहे वन्दामहे वन्दे वन्दावहे वन्दामहे। अस्तु, इदानीम् एवं तत्र एकवचन प्रयोगः कृतः। तदनन्तरं वन्द् धातोः तत्र अर्थः किं भवति? वदि अभिवादन स्तुत्योः इति। पार्वती परमेश्वरौ, तत्र द्वन्द्वसमासः, पार्वती च परमेश्वर च पार्वती परमेश्वर, द्वन्द्वसमासः, अकारान्तः पुल्लिङ्गः। तत्र प्रथमं लिङ्गवचन तत्सर्वं वक्तव्यम्, अकारान्तः पुल्लिङ्गः। द्वितीया विभक्ति द्विवचनं, द्वितीया विभक्तिः द्विवचनम्। अग्रे परम ईश्वरः, परमेश्वरः इत्यस्ति, परमः ईश्वरः, तत्र कर्मधारय समासः इति। अस्य विषये अग्रे पश्यामः। पार्वती च परमेश्वरः च, तत्रापि द्वन्द्वसमासः। पर्वतस्य, तत्र पार्वती इत्यस्य किल, तत्र पर्वतस्य अपत्यं स्त्री पार्वती, तत्र एवमेव वक्तव्यं वा इति नास्ति, पर्वतस्य पुत्री पार्वती इत्यपि वक्तुं शक्यते, किन्तु व्याकरणरीत्या एवं वदामः चेत् तदेव सम्यक् भविष्यति इति। तत्र पर्वतशब्दः अण् प्रत्ययः, तदनन्तरं स्त्री प्रत्ययः ङीप् इति, स्त्री प्रत्ययः। अग्रे अलङ्कारः, अलङ्कारं तु पठितवन्तः वयं, वक्तुं शक्यते वा? उषा पाटील् महोदय वदति वा? उषा पाटील् महोदय,
आं भगिनि हा हा। उपारो उपमा उपमा अस्ति जगतः पितरौ माता पितरौ पार्वती परमेश्वरौ कीदृश उपमा माता अस्ति? माता पितरस्य माता पितर उपमेयं पार्वती परमेश्वरौ उपमानम् वागर्थ मनीषा महोदये भवती। पार्वती परमेश्वरौ इति उपमेयं वागर्थाविव इति उपमानम् इव वागर्थ इति उपमानम् इव इति उपमावाचकशब्दः अतः उपमा अलङ्कारः साधारण धर्म संपृक्तौ इति साधारण संपृक्तत्वम् इति समानधर्मः साधारण तत्र उपमालङ्कारः इति सर्वे सम्यक् पूर्णोपमा। उक्तवन्तः। उपमालङ्कारस्य लक्षणं किम्? उपमालङ्कारस्य लक्षणम् उपमान उपमेययोः सादृश्यम् तत्र उपमा यत्र सादृश्यलक्ष्मीः उल्लसति द्वयोः इति उपमायाः लक्षणं भवति। तत्र उपमेयः अस्ति पार्वती परमेश्वरौ इति। उपमानमस्ति वागर्थौ शब्दार्थौ वागर्थौ। उपमावाचकः इव इव। साधारणधर्मः संपृक्तत्वम् संपृक्तत्वम् इत्युक्ते नित्यसम्बद्धत्वम्। एवमेव। अत्र पूर्णोपमा वा लुप्तोपमा वा? पूर्णोपमा पूर्णोपमा। किमर्थम् इत्युक्ते तत्र सर्वाणि अङ्गानि सर्वमस्ति तत्र अस्तु। अग्रे छन्दसः विषयं पश्यामः। तत्र अनुष्टुप् छन्दः श्लोकः इति वृत्तमस्ति। अत्र टङ्कणदोषः वृत्तं श्लोकः इति। तत्र अनुष्टुप् छन्दः। तत्र अनुष्टुप् छन्दः किं वदति? यत्र प्रतिपादे 8 अक्षराणि सन्ति तादृश वृत्तानि सर्वाणि अनुष्टुप् इति कथ्यते इति। तत्र किं भवति इत्युक्ते पञ्चमं लघु सर्वत्र। श्लोकस्य पञ्चम अक्षरं लघु भवति। सप्तमं द्विचतुर्थयोः। तत्र द्वितीयपादे तदनन्तरं चतुर्थपादेषु सप्तम लघु भवति। गुरु षष्ठं च पादानां तत्र चतुर्थपादे षष्ठः गुरुः। एवम्। चतुर्थपादेन सर्वत्र गुरु षष्ठः अक्षरं गुरु भवति इति। पञ्चम अक्षरं लघु भवति सर्वेषु पादेषु। सप्तमं द्विचतुर्थयोः। द्वितीयपादेषु चतुर्थपादेषु च सप्तमम् अक्षरं लघु भवति। तदनन्तरं
चतुर्णां पादानां षष्ठम् अक्षरं गुरु भवति। तादृश श्लोकः तादृश श्लोकाः अनुष्टुप् छन्दसि वर्तन्ते इति वक्तुं शक्नुमः। तदनन्तरम् अस्माकं कोविदपाठ्यपुस्तके किं दत्तम् इत्युक्ते इतोपि स्पष्टतया दत्तमस्ति। तत्र श्लोके इत्युक्ते श्लोक इति वृत्तमस्ति किल, तस्य विषये श्लोके षष्ठं गुरु ज्ञेयं सर्वत्र लघु पञ्चमम् इत्युक्ते श्लोक इति वृत्ते षष्ठं गुरु इति ज्ञातव्यम्। सर्वेषु पादेषु लघु इति पञ्चमं लघु इति ज्ञातव्यम्। तदनन्तरं द्वितीय तुर्ययोः सप्तमं ह्रस्वम् अन्यत्र गुरु इति ज्ञातव्यम्। इत्युक्ते द्वितीय पादे तुर्य इत्युक्ते अन्तिमपादेषु सप्तमं ह्रस्वं भवति। अन्यत्र गुरु। एवम् एकवारं वयं श्लोकं पश्यामः, तदा सम्यक् अवगम्यते। गुरु। इदानीं वयम् अत्र एव एतस्य एव श्लोकस्य तत् गुरु लघु कुर्मः, तदा सम्यक् अवगम्यते। न श्रूयते महोदय। न श्रूयते वा? एकनिमिषम्। इदानीं श्रूयते वा? इदानीं गुरु लघु कुर्मः। ह्रस्वं च उक्तं, गुरु लघु अपि उक्तं, तत्र न अवगतम्। अन्ययोः गुरु अन्ययोः इत्युक्ते प्रथमा द्वितीय तुर्ययोः ह्रस्वम् इत्युक्ते किम्? ह्रस्वम् इत्युक्ते लघु। लघु सेम् इत्युक्ते लघु तदेव। अस्तु, इदानीं गुरुचानयो इत्युक्ते प्रथमा तृतीय पादे सप्तमं वा? प्रथम तृतीय पादे सप्तमं गुरु वा? अत्र एव दत्तं किल, गुरु षष्ठं दत्तमस्ति। तदनन्तरं पञ्चमं लघु इति दत्तमस्ति। एवमेव एतदेव श्लोकस्य इतोपि विवरणम् अत्र स्पष्टतया दत्तं तदेव। पञ्चमं लघु सर्वत्र गुरुषष्ठं च द्विचतुर्थयोः इत्युक्ते द्वितीयपादे पादे च गुरुषष्ठं च पादानां चतुर्णां स्याद् अनुष्टुभिः अनुष्टुप् छन्दसि। ओके। अत्र प्रथमं वयं तस्य गणविभागं कुर्मः। वदन्तु। अहं वदामि वा महोदय? वदतु। वा गुरु ग guru because the artha next one is the samyukta aksharam. Artha pi guru. Vi laghu, va laghu, sa laghu, no, sa guru, pru api guru, tau api guru. Guru, laghu,
लघु लघु Guru, guru, guru. गुरु गुरु Guru. हम्म, Vapi guru. हम्म, Gapi guru. Irtha api guru. हम्म, Pra laghu. हम्म, Ti laghu. हम्म, Pa guru. हम्म, Tha laghu. हम्म, Ye guru. Padante guru. हम्म, Ja laghu. हम्म, Ga laghu. हम्म, Tah guru. हम्म, Pi laghu. हम्म, Ta laghu. Rao guru. हम्म, Va guru. हम्म, De guru. हम्म, Papi guru. हम्म, Rva laghu. Ti guru. हम्म, Pa laghu. हम्म, Ra laghu. हम्म, Me guru. हम्म, Shva laghu. हम्म, Rao guru. हम्म। इदानीम् अन्यः कोऽपि वदतु तत्र गणविभागः कथं करणीयम् इति। माधुरी महोदय भवती वदतु। अहं वदामि। हम्म, वागर्था हम्म, एक गणमस्ति। हम्म, विवस हम्म, पृक्तौ वा गर्थप्र हम्म, पिपत्त हम्म, ये हम्म, जगतः हम्म, पितरौ हम्म, वन्देपा हम्म, रवतीप हम्म, रमेश्व अस्तु। हम्म। इदानीं गणः किम् इति वदति वा? सर्वगुरु अस्ति चेत् मगणः मगण मगणः। लघु लघु गुरु अस्ति चेत् सगणः Sagana. सगणः। मगणः मगणः मगण अत्र गुरु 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 अस्ति अतः मगणः। अन्त्यलघु अन्त्यलघु अस्ति चेत् सगण तगणः। अग्रे मध्यलघु रगण रगण Jagana. मध्य गुरु अस्ति मध्य मध्यगण जगण Jagana. जगणः। अग्रे जगणः सगणः सगणः। तदनन्तरमपि सगण सगणः एव। Magana. मगण मगण। जगण जगण गुरु मध्य गुरु अस्ति। मध्य गुरु अस्ति चेत् जगणः जगणः। अत्रापि जगणः। इदानीं वयम् इतः पूर्वं किं पठितवन्तः? तत्र पञ्चमं लघु इति पठितवन्तः। अत्र पञ्चमं लघु अस्ति। पुनः षष्ठम गुरु षष्ठः गुरुः अस्ति। तदनन्तरं सप्तमं प्रथम द्वितीय चतुर्थपादे लघु। अत्र प्रथमं पादं इति स्वीकुर्मः। तत्र एकवारं श्लोकम् उक्त्वा तत्र पादस्य
अभ्यासं कुर्मः। कुत्र तत्र विरामः भवति? इदानीं चत्वारः पादाः सन्ति किल अत्र? तत्र चत्वारः पादाः सन्ति। तत्र कथं श्लोकस्य उच्चारणं कुर्मः? वागर्थाविव सम्पृक्तौ तत्र वागर्थप्रतिपत्तये अष्टशब्द अष्टवर्णः इदानीं वन्दे तत्र किं कुर्मः इत्युक्ते वागर्थाविव सम्पृक्तौ इत्यत्र एकः पादः विरामः पादः। वागर्थप्रतिपत्तये इत्यत्र एकः पादः। जगतः पितरौ वन्दे इत्यत्र एकः पादः। तदनन्तरं पार्वती परमेश्वरौ इत्यत्र एकः अन्तिमपादः। इदानीं तत्र वागर्थाविव सम्पृक्तौ इत्यत्र प्रथमपादे किञ्चित् कार्यम् अस्ति वा? सप्तम गणं गुरु सप्तम गुरु सप्तमाक्षरं गुरु अस्ति। पञ्चमलघु अस्ति। पञ्चमं लघु षष्ठ गुरु। अत्र पञ्चमः अत्र अस्ति किल? सप्त अपि गुरु। तदनन्तरं द्वितीयपादे किम् उक्तं? श्लोकः किं वदति? सप्तमं लघु सप्तमं लघु अस्ति किल? तदनन्तरं तृतीयपादे किं भवति? पञ्चमं लघु षष्ठं गुरु षष्ठं गुरु। तदनन्तरम् अन्तिमपादे पञ्चमं लघु, षष्ठगुरु, सप्तमं लघु। सप्तमं गुरु। इत्युक्ते एकं द्वे त्रीणि चत्वारि पञ्च। तो श्व गुरु होना चाहिए। वा गुरु वापि गुरु अस्ति। वा सप्तमम् अस्ति। अन्तिमपादे कार्यं किम्? अन्तिमपादे अपि पञ्चमं लघु। सर्वत्र पञ्चमं लघु एव। षष्ठमं गुरु सप्तमं लघु भवति। अतः अत्र पार्वती परमेश्व इत्यत्र लघु। अवगतं वा? सर्वेषु पादेषु षष्ठः गुरुः। एवम् अस्ति वा? षष्ठः गुरु अस्ति वा? अतः श्लोकः अपि सम्यक् इदानीं श्लोक इति वृत्तम् अस्ति। अनुष्टुप् छन्दसि बहवः वृत्तयः सन्ति। अत्र श्लोक इति वृत्तं स्वीकृतं महाकविना कालिदासेन। अवगतं वा? भगिनी, गायत्री मन्त्रम् अनुष्टुप् छन्दः न? आम्। तत्र विष्णुसहस्रनामं स्वीकुर्मः चेत् तत्रापि अनुष्टुप् छन्दः इति तत्र श्लोके एव आगच्छति किल? अनुष्टुप् छन्दः इति। रामरक्षा अपि अनुष्टुप् छन्दसि अस्ति। सम्यक्। अस्तु। इदानीं किं कुर्मः? छन्दसां विषये
प्रश्नः अस्ति वा? गतकक्ष्यायाः पाठे किञ्चित् तत्र प्रश्नाः सन्ति वा? नास्ति इति चेत् अद्य एकं कार्यं कुर्मः। तत्र एतदस् एकनिमिषं। तत्र पञ्चमी विभक्तिम् एकवारं पश्यामः इति अहं चिन्तयामि। इदानीं 10 निमेषाः सन्ति। पञ्चमी विभक्तेः विषयं किञ्चित् वक्तुम् इच्छन्ति वा? भीति भयं भीः शब्दाः सन्ति, तत्र पञ्चमी तत्पुरुषः भवति। चोरात् भयं, व्याघ्रात् भीः, अन्यत् किमपि? पतति। इत्युक्ते तत्र किं भवति? वियोग अपद। एकनिमिषम् अत्र पश्यामः। पंचमेन्तं पदं योग भय भीति भीतः भीः। तत्र किं भवति? पञ्चम्यन्तं सुबन्तं भवति। तस्य भय भीति भीत भी इत्यादि शब्देषु समासः भवति। चोरात् भयम् इत्युक्ते चोर भयम्। सिंहात् भीतिः सिंह भीतिः। एवं व्याघ्रात् भीतः तत्र व्याघ्रभीतः। अग्रे वृश्चिकात् भीः तत्र वृश्चिकभीः। अवगतं वा? अत्र भयम् इत्यस्ति चेत् चोरभयम् इत्येव कर्तव्यम्। भीतिः अस्ति चेत् सिंहभीतिः। व्याघ्रात् भीतः इति वदामश्चेत् व्याघ्रभीतः। वृश्चिकात् भीः वृश्चिकभीः। अत्र भीतिः शब्दः स्त्रीलिङ्गः। भयम् इति नपुंसकलिङ्गशब्दः। अवगतं वा? आम्। भीः शब्दः अपि स्त्रीलिङ्गे अस्ति। स्त्रीलिङ्गः। आम्। भीतः इति लिङ्गत्रयेषु भवति। भीतिः स्त्रीलिङ्गशब्दः। मति मति। अस्तु। इदानीं वालिनः भीतः। वालिभीतः। कः? वालिभीतः। सुग्रीवः। वालिभीतः सुग्रीवः ऋष्यमूकपर्वते अवसत्। चोरेभ्यः भयेन वयं गृहं कीलयित्वा स्वपिमः। चोरभयेन। तत्र चोरभयेन वयं गृहं कीलयित्वा स्वपिमः। चोरात् इत्युक्ते किम्? स्वपिमः निद्रां कुर्मः। पापात् भीतिः मनुष्यं पुण्यकर्माणि प्रवर्तयेत्। अत्र पापभीतिः
पुण्यकर्माणि प्रवर्तयति। पापभीतिः किं करोति? मनुष्यं पुण्यकर्मं कर्तुं प्रवर्तयति। हनुमान् राक्षसीभ्यः भीतां सीताम् आश्वासयामास। राक्षसी भीतां सीताम्। अग्रे जनाः निर्जनेषु प्रदेशेषु चोरभयात् न सञ्चरन्ति। चोरेभ्यः भयम् चोरात् भयं चोरभयं चोरेभ्यः भयम्। अग्रे वने हरिणः सिंहभीत्या पलायते। तत्र सिंहात् भीति अत्र सिंहात् भीतिः सिंहभीतिः सिंहभीत्या पलायते। तया सः गजः व्याघ्रभीतः अरण्यात् बहिः निर्गतः। अत्र व्याघ्रात् भीतः व्याघ्रात् भीतः व्याघ्रभीतः अग्रे अहं वृश्चिकभिया अंधकारे न अटामि। वृश्चिकात् भिया वृश्चिकात् भीः वृश्चिकभीः वृश्चिकभिया अंधकारे न अटामि। अवगतं वा? अत्र प्रश्नः अस्ति वा? नास्ति। पुनः वदतु महोदय। व्याघ्र शब्दे भवति तदा तकार अस्ति। महोदय न श्रुतं सम्यक्। व्याघ्रात् इति शब्दे तकार भविष्यति। तत्र तत्र टङ्कणदोषः। अस्तु अग्रे तत्र किम् इत्युक्ते पञ्चम्यन्तं सुबन्तं तत्र पूर्वपदं भवति। उत्तरपदे तु भयभीति भीत भी इति शब्दाः भवन्ति। चोरभयं सिंहभीतिः व्याघ्रभीतः वृश्चिकभीः इति उदाहरणानि। विग्रहवाक्यं चोरभयम् इत्युक्ते चोरात् भयं, सिंहभीतिः इत्युक्ते सिंहात् भीतिः, व्याघ्रभीतः इत्युक्ते व्याघ्रात् भीतः, वृश्चिकभीः इत्युक्ते वृश्चिकात् भीः। तत्रापि टङ्कणदोषः। अस्तु महोदय, परम् इति अपि अस्ति वा पञ्चम तत्पुरुषसमासे? रामात् परं दैवं नास्ति, रामपरं दैवम् अस्ति वा? परम् अस्ति। रामात् परम् इत्यत्र तत्र समासः नास्ति किल? समासः वा? रामपरं दैवं नास्ति अस्ति वा इति अहं पृच्छामि। Somewhere I thought I've seen it. रामपरं दैवम् इत्युक्ते तत्र वदतु महोदय, वक्तुम् इच्छति वा? अत्र भय शब्दः यदस्ति तस्य एव पञ्चमी विभक्त्याः पञ्चमी तत्पुरुषस्य विषये आगच्छति।
अन्यत् परम् इति आगच्छति चेत् तत्र अन्यत् नियमः भवति, तदग्रे पश्यामः। अवगतं वा? पञ्चमी तत्पुरुषः इत्युक्ते भयभीतभिः, एतदेव स्वीकर्तव्यम्। अस्तु, सम्यक् अभ्यासं कुर्वन्तु। पञ्चमी तत्पुरुषः इति अधिकं नास्ति इति अहं अद्य एव तस्य अत्र वक्तुं चिन्तितवती। अग्रे षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषः इति अस्ति। तदनन्तरम् अन्य प्रभेदान् वयं पश्यामः। इदानीं छन्दसां विषये सम्यक् अवगमनं भविष्यति इति मन्ये। किञ्चित् प्रश्नाः सन्ति चेत् वाट्सप् मध्ये प्रेषयन्तु। आमाम्। अस्तु, समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अत्र रघुवंश श्लोकस्य इतोपि अस्ति, विषयः अस्ति, तद् अग्रिमकक्ष्यायां पठिष्यामः। अस्तु, धन्यवादः। पुनर्मिलामः।